रासक्रीडावसरे गोपिकानां मदं मानं च प्रशमयितुं भगवान् कृष्णः तत्र एव अन्तर्धीयते। विरहसन्तप्तगोपिकाः कृष्णम् अन्विष्य वने वने अटन्ति। जयति तेऽधिकं कृष्णा जन्मना व्रजा श्रयत इन्दिरा कृष्णा शश्वदत्र हि दयितदृश्यनां कृष्णादिक्षु तावका त्वयि धृतासव कृष्णा त्वां विचिन्वते शरदुदाशये कृष्णा साधुजातसत् सरसिजोदर कृष्णा श्रीमुषादृशा सुरतनाथ ते कृष्णा शुल्कदंसिका वरदनिघ्नतो कृष्णानेह किं वधा विषजलाशयात् कृष्णा व्यालराक्षसात् वर्षमारुतात् कृष्णा वैद्युतानलात् वृषमयात्मजात् कृष्णा विश्वतो भयात् ऋषभते वयं कृष्णा रक्षितामुः न खलु गोपिका कृष्णानन्दनो भवान् अखिलदेहिनां कृष्णा अन्तरात्मदृक् विखनसार्थितो कृष्णा विश्वगुप्तये सख उदेयिवान् कृष्णा सात्वतां कुले विरचिताभयं कृष्णा वृष्णिधुर्यते चरणमीयुषां कृष्णा संसुतेर्भयात् करसरोरुहं कृष्णा कान्तकामदं शिरसि देहिनः कृष्णा श्रीकरं गृहम् व्रजजनार्तिहन् कृष्णा वीरयोषितां निजजनस्मय कृष्णा ध्वंसिनः स्मिते भज सखे भवत्कृष्णा किङ्करीस्मनो जलरुहाननं कृष्णा चारुदर्शय प्रणतदेहिनां कृष्णा पापकर्शनं तृणचरानुगं कृष्णा श्रीनिकेतनं फणिफणार्पितं कृष्णा ते पदाम्बुजं कृणुकुचेषु न कृष्णा कृन्धिहृच्छयम् मधुरया गिरा कृष्णा वल्गुवाक्यया बुधमनोज्ञया कृष्णा पुष्करे क्षणा विधिकरीरिमा कृष्णा वीरमुह्यति अधरसीधुना कृष्णा प्याययस्वना तव कथामृतं कृष्णा तप्तजीवनम् कविभिरीडितं कृष्णा कल्मषापहम् श्रवणमङ्गलं कृष्णा श्रीमदाततं भुवि गृह्णन्ति कृष्णा भूरिदा जना प्रहसितं प्रिय कृष्णा प्रेमवीक्षणं विहरणं च ते कृष्णा ध्यानमङ्गलम् रहसि संविदो कृष्णाया हृदि स्पृशा कुहकनो मनः कृष्णा क्षोभयन्ति चलसि यद्व्रजात् कृष्णा चारयन् पशून् नलिनसुन्दरं कृष्णा नाथ ते पदम् शीलतृणाङ्गुरैः कृष्णा सीदतीति न कलिलतामनः कृष्णा कान्त गच्छति दिनपरीक्षये कृष्णा नीलकुन्दले वनरुहाननं कृष्णा बिभ्रदावृतं घनरजस्वलं कृष्णा दर्शयन्मुहुः मनसि न स्मरं कृष्णा वीरयच्छसि प्रणतकामदं कृष्णा पद्मजार्चितं
धरणिमण्डनं कृष्णाध्येयमापदि चरणपङ्कजं कृष्णाशन्तमञ्चते रमणनस्तनेषु कृष्णारर्पयादिहन् सुरतवर्धनं कृष्णाशोकनाशनं स्वरितवेणुना कृष्णासुष्ठुचुम्बितम् इतररागवी कृष्णस्मारणं नृणां वितरवीरन कृष्णा ते धरामृतम् अटति यद्भवान् कृष्णा अन्निकाननं त्रुटिर्युगायते कृष्णा त्वामपश्यताम् कुटिलकुन्दलं कृष्णा श्रीमुखं च ते जड उदीक्षतां कृष्णा पक्ष्मकृदृशाम् पतिसुतान्वय कृष्णा भ्रातृबान्धवान् अतिविलङ्घ्यते कृष्णान्द्यञ्च्युतागता गतिविदस्तवोत्कृष्णा गीतमोहिता कितवयोषिता कृष्णा कस्त्यजेन्निशि रहसि संविदं कृष्णा हृच्छयोदयं प्रहसिताननं कृष्णा प्रेमवीक्षणम् बृहदुरश्रियो कृष्णा वीक्ष्य धामते मुहुरतिस्पृहा कृष्णा मुह्यते मना वृजजनौकसां कृष्णा व्यक्तिरङ्गते वृजिनहन्त्र्यलं कृष्णा विश्वमङ्गलम् त्यजमनार्चना कृष्णा त्वत्स्पृहात्मनां स्वजनहृदृजां कृष्णायन्निषूदनम् यत्ते सुजातचरणाम्बुरहंस्तनेषु भीताशने प्रियदधीमहि कर्कशेषु तेनाडवीमटसि तद्व्यथतेन किं स्वेत् कूर्पादिभिर्भ्रमति धीर्भवदायुषां नः श्रीशुक उवाच इति गोप्य प्रगायन्त्यप्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः तासामाविरभूचौरिस्मयमानमुखाम्बुजा पीताम्बरधरस्वर्गी साक्षान्मन्मथः